ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासप्रकरणे तत्पुरुषसमासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे आदौ तावत् कालाः इति एतस्य सूत्रस्य अर्थः दृष्टः। कालवाचिप्रकृतिकद्वितीयान्ताः क्तप्रत्ययान्तप्रकृतिकसुबन्तेन वा समस्यन्ते इत्यर्थः। ततः तत्र मासप्रतिमः प्रतिपच्चन्द्रः इति उदाहरणं दृष्टं। किञ्च अनत्यन्तसंयोगार्थमिदं वचनं भवति इति अपि अस्माभिः तत्र दृष्टम्। अपि च मासप्रमितः प्रतिपच्चन्द्रः इत्यस्य अर्थः दृष्टः। मासं परिच्छेत्तुमारब्धवान् इति। ततः अत्यन्तसंयोगे च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र कालवाचकेन अत्यन्तसंयोगे अत्यन्तसंयोगे कालवाचिनः द्वितीयान्ताः सुबन्तेन सह वा समस्यन्ते इति अर्थः दृष्टः। अक्तान्तार्थमिदं वचनम् इति तत्र सिद्धान्ततया मूले उक्तं। मुहूर्तं सुखं मुहूर्तः सुखम् इति तत् उदाहरणं साधितं। ततः तृतीया तत्कृतार्थेन गुणवचनेन इति सूत्रं पठितम्। अत्र तत्कृत इति लुप्ततृतीयाकं पदं भवति इति पठितं। किञ्च तृतीयान्तं तृतीयान्तार्थकृतगुणवचनेन अर्थशब्देन च सह प्राग्वत् इति सूत्रस्य अर्थः दृष्टः। शङ्कुलया खण्डः शङ्कुलाखण्डः इति उदाहरणं तत्र साधितं। धान्येन अर्थः धान्यार्थः इति च उदाहरणान्तरं तत्र दृष्टं। प्रत्युदाहरणं तु अक्षणाकाणः इति दृष्टं। ततः पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्षणैः इति अग्रिमं सूत्रम् अस्माभिः पठितम्। एते पूर्वादयः ये वर्तन्ते एतैः सह तृतीयान्तं समस्यते तत्पुरुषसमासः भवति इति सूत्रस्य अर्थः दृष्टः। मासपूर्वः मातृसदृशः मातृसमः माशोनं कारशापणं माशविकलं वाक्कलहः आचारनिपुणः गुडमिश्रः आचारश्लक्षणः इत्यादीनि उदाहरणानि तत्र दृष्टानि। तत्र मिश्रं चानुपसर्गमसन्धौ इति ज्ञापकबलात् अस्माभिः गुडसम्मिश्राः धानाः इति उदाहरणं तत्र साधितं। ततः अवरस्योपसङ्ख्यानम् इति वार्तिकं पठितं। मासेन अवरः मासावरः इति च उदाहरणं दृष्टं। तदनन्तरं कर्तृकरणे कृता बहुलम् इति अग्रिमं सूत्रम् अस्माभिः पठितं। कर्तरिकरणे च तृतीया कृदन्त्येन बहुलं प्राग्वत् इति सूत्रस्य अर्थः दृष्टः। प्राग्वत् नाम तत्पुरुषसमासः च अयं भवति इति। हरिणात्रातः हरित्रातः नखैर्भिन्नः नखभिन्नः इति उदाहरणद्वयं दृष्टं। ततः नखनिर्भिन्नः नखभिन्नः इति साधितमेव। नखनिर्भिन्नः इत्यस्य नाम समस्तपदस्य सिद्ध्यर्थम् एकं परिभाषावचनम् अस्माभिः पठितं। कृदग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति।
अतः निर्भिन्नम् इत्यत्र निर् इत्येतस्य गतिसंज्ञा भवति इति कृत्वा तत्र गतिपूर्वकस्यापि ग्रहणं कृतग्रहणेन सति भवति। अतः क्तान्तान्तेन निर्भिन्न इति शब्देन सह अपि समासः अत्र भवत्येव। तत्र प्रत्युदाहरणं दृष्टं कर्तृकरणे इति किं भिक्षाभिः उषितः। अत्र हेतौ तृतीया भवति, करणतृतीया वा कर्तृतृतीया वा न भवति इत्युक्तम्। ततः बहुलग्रहणं सर्वोपाधिव्यभिचारार्थम् इति तत्रोक्तम्। तेन दात्रेण लूनवान् इत्यादौ न इति अपि तत्र प्रतिपादितं। नाम क्तप्रत्ययः एव कृतप्रत्ययः अत्र गृह्यते, तद्भिन्नः अन्यः यः कोऽपि कृतप्रत्ययः अत्र नैव गृह्यते इति बहुलग्रहणसामर्थ्यात् अर्थः लभ्यते। कृता किं काष्ठैः पचतितराम्। पचतितराम् इत्यत्र तराम् इति एतावान् भागः यः वर्तते सः तद्धितत्वं भजते। नाम तद्धितान्तत्वम् अस्य वर्तते। अतः प्रकृते तत्र तद्धितान्तेन समासः यथा न स्यात् तदर्थं कृताः इत्युक्तम्। एवं खलु अन्यथा काष्ठपचतितरामिति अनिष्टप्रयोगः अपि भवति स्म, सः मा भूत् इत्येतदर्थं कृता इति उक्तं सूत्रे। समीचीनं। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमस्माभिः दृष्टाः। ननु कृदन्तस्य समर्थविशेषणत्वेऽपि समासप्रत्ययविधौ तदन्तविधिप्रतिषेधान् नखनिर्भिन्नः इत्यत्र न स्यादित्यत आह। कृतग्रहण इति परिभाषेयं गतिरनन्तरः इति सूत्रे भाष्ये स्थिता पचतितरामिति। अतिशयेन पचति इत्यर्थः। अतिशायने तिङश्च इत्यनुवृत्तौ द्विवचनविभज्योपपदे सर्वीयसनो इति तर्पु। किमे तिङां व्ययघाताम्बद्रव्यप्रकर्षे इत्याम्। अत्र तद्धितान्तेन समासनिवृत्त्यर्थं कृतग्रहणमिति भावः इत्युक्तम्। ततः अग्रे इतः परम् अस्माभिः पठनीयमस्ति। एतावत्पर्यन्तः व्याख्याभागः, किञ्च एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयं द्वितीयः पाठः तत्पुरुषप्रकरणस्य अस्माकं क्रमे सम्पन्नः। अधुना तावत् तत्र तत्पुरुषसमासप्रकरणस्य अस्माकं क्रमे तृतीयः पाठः तत्र आरब्धो भवति। अत्र अग्रिमं सूत्रम् अधुना तावत् अस्माभिः पठ्यते। तत्र अग्रे सूत्रं भवति कृत्यैरधिकार्थवचने इति। कृत्यैः तृतीयान्तं पदं भवति, तृतीयाविभक्तेः एकवचनान्तम्। अधिकार्थवचने तत्र अधिकः अर्थः अधिकार्थः। अस्य कोऽर्थः इतोपि विस्तरेण वक्ष्यते। अधिकः नाम अध्यारोपितः इति अर्थः अत्र स्वीक्रियते, विशेषेण इतोपि अग्रे वक्ष्यते। अधिकः अर्थः अधिकार्थः। अधिकार्थस्य वचनम् अधिकार्थवचनं। सम्यक् तस्मिन् अधिकार्थवचने इति। अतः कर्मधारय गर्भषष्ठी तत्पुरुषसमासः तस्मिन् पदे भवति। सुबामन्त्रदेवराङ्वत्स्वर इत्यतः सुप् सः सुपा समासः, प्राकडारसमासः इत्यतः समासः, तत्पुरुषः विभाषा तृतीया तत्कृतार्थेन गुणवचनेन इत्यतः तृतीया, कर्तृकरणे कृता बहुलम् इत्यतः कर्तृकरणे
इत्यस्य च पदस्य अत्र अनुवर्तनं भवति। समीचीनं। ततः कः सूत्रार्थः किञ्च कथयति व्याख्याता इति पश्यामः। कथयति अर्थवादवचनमिति। मूले किन्नाम अधिकार्थवचनम् इत्येतस्मिन् विषये उच्यमानं वर्तते। अर्थवादवचनं मूले पङ्क्तिः पठनीया। तत्रोक्तं स्तुतिनिन्दाफलकम् अर्थवादवचनम् अधिकार्थवचनम् इति। समीचीनम्। स्तुतिनिन्दाफलकम् अर्थवादवचनम् अधिकार्थवचनं भवति। अर्थवादवचनं नाम व्याख्याता कथयति अविधायकोक्तिः इत्यर्थः। इतोपि वयं पश्यामश्चेत् असदुक्तिः इति। असदुक्तिः अपि अर्थवादवचनमिति उच्यते। पादटिप्पणीकारः कथयति असदुक्तिः इति क्वचित् पाठः, नाम बालमनोरमायाः अविधायकोक्तिः इत्यपेक्षया असदुक्तिः इत्यपि कश्चन पाठः तत्र दृश्यते। समीचीनं। ततः कथयति व्याख्याता, नाम तद् मूले यदुक्तं खलु स्तुतिनिन्दाफलकम् अर्थवादवचनम् अधिकार्थवचनम्, एतस्य इतोपि परिचयः नाम अस्य अर्थस्फोरणम् अधिकार्थवचनं नाम किम् इत्येतस्य विषयस्य इतोपि आधिक्येन अर्थस्फोरणम् अस्माकम् उदाहरणपठनवेलायां भविष्यति। समीचीनं। तत्र उदाहरणानि अग्रे द्रष्टव्यानि सन्ति। मूले सूत्रार्थः दृष्टः खलु, नाम तत्र नाम अधिकार्थवचने गम्यमाने कर्तरिकरणे च तृतीया कृत्यैः सह प्राग्वत् इति। नाम कर्तरिकरणे च तृतीया यद्वर्तते अथवा कर्तरिकरणे तृतीया तदन्तं यत् प्रातिपदिकं तत् कृत्यैः सह प्राग्वत् समस्यते इति। अधुना प्राग्वत् नाम कोऽर्थः? नाम अयं तत्पुरुषसमासः भवति इति भावः। सम्यक्। अपि च कृत्यैः कृत्याः इत्यपि प्रत्ययविशेषस्य संज्ञा अस्ति। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, नाम कृत्यप्रत्ययान्तैः इति भावः। तत्र कृदन्तप्रकरणं वर्तते। तस्मिन् कृदन्तप्रकरणे कृत्यप्रत्ययाः सन्ति, तव्यत् अनियर् अण्यत् यत् इत्यादयः। समीचीनं। ते च अनुपदमेव अस्माभिः कृदन्तप्रकरणे अग्रे सविस्तरं पठिष्यन्ते। सम्यक्। अतः तैः कृत्यप्रत्ययैः एवं खलु करणे करणतृतीयान्तं कर्तृतृतीयान्तं वा पदं समस्यते इति। उदाहरणं द्रष्टव्यं। वातच्छेद्यं तृणम् इति समस्तपदं नाम साधनीयं पदं किम् अस्ति? वातच्छेद्यं। तस्य तत्र विग्रहं प्रकटयति व्याख्याता। विग्रहं लिखति किं? वातेन छेद्यम् इति विग्रहः। एवं खलु वातेन छेद्यं वातच्छेद्यं कथयति छेत्तुं योग्यम् इत्यर्थः। छेद्यम् इत्यस्य कथं कृत्यप्रत्ययान्तत्वं वर्तते इत्येतं विषयं कथयन् अस्ति। छेत्तुं योग्यं कथमयम् अर्थः आयातः इति चेत् कथयति ऋहरोर्ण्यत् इति
कृत्यप्रत्ययः छिदिरछेदने छिद् धातुः भवति, ततः ण्यति सति ण्यतः य इति अवशिष्यते, धातोः गुणः भवति छेद् य छेद्या इति रूपं सिद्धं भवति। अतः कृत्यप्रत्ययान्तत्वं छेद्य इत्येतस्य अस्ति। नाम इदं तृणं वातच्छेद्यम् अस्ति, तर्हि अत्र अधिकार्थवचनं गम्यमानं वर्तते। अधिकार्थवचनं किं? स्तुतिनिन्दाफलकं। स्तुत्यर्थं क्रियमाणं वचनम् अतिरिक्तं वचनं तदपि अधिकार्थवचनं भवति, निन्दार्थं क्रियमाणम् अधिकं वचनं तदपि अधिकार्थवचनं भवति इति भावः। तर्हि इदं तृणं वातच्छेद्यम् अस्ति, कथम् अत्र स्तुतिः, कथं वा निन्दा गम्यमाना? तत् कथयति। कोमलत्वेन स्तुतिः, व्याख्याता स्पष्टीकुर्वन् अस्ति। कोमलत्वेन स्तुतिः, ओह् तावत् कोमलं तृणं वर्तते यत् वातेनैव अस्य छेदः जायते, वायुनैव छेदः जायते। अतः कथयति कोमलत्वेन स्तुतिः, दुर्बलत्वेन निन्दा वा। तावत् नाम शक्तिहीनम् इदं तृणं वर्तते, वातेनापि अस्य छेदः जायते। अतः अधिकार्थवचनमत्र वर्तते, तत् प्रसङ्गानुरोधेन अवगन्तव्यम्। अत्र स्तुतिः विवक्षिता वा निन्दा विवक्षिता वा इति इत्यस्ति कश्चन विशेषः अत्रत्य उदाहरणे। अस्मिन् उदाहरणे उदाहरणान्तरं प्रस्तूयते काकपेया नदी। तत्र काकयेन पेया वा काकैः पेया वा इति विग्रहः। समासः भवति कृत्यैरधिकार्थवचने इत्यनेन, परन्तु पेय इत्येतस्य कथं कृत्यान्तत्वम् अथवा कृत्यप्रत्ययान्तत्वम् इति अस्ति द्रष्टव्यम्। कथयति अचोयत् इति यत् पापानेति धातुः भवति, तस्मात् पायत् ईद्यतिति ईत्वं, नाम पा इत्यत्र यः आकारः वर्तते खलु तस्य स्थाने ईकारः भवति। गुणः पेय नैव नदी इत्येतस्य विशेषणं खलु, अतः टाप् प्रत्ययः, टापि सति काकपेया इति तत्र भवति सिद्धं। सम्यक्। तत्र अत्रापि अधिकार्थवचनमस्ति, नाम स्तुतिरपि अस्ति निन्दापि अस्ति। किं कथयति अत्र पूर्णाम्भस्त्वेन स्तुतिः। एवं खलु, नाम पूर्णं वर्तते अम्भः, नाम जलं यस्यां, नाम अस्यां नद्यां जलं तावदुपरि अस्ति यत् काकाः अपि तटे स्थित्वा पीत्वा गच्छन्ति। अतः नाम तावत् जलं नाम अस्ति, नाम तटेन सह एव यस्याः जलं वहति, अतः अथवा यस्याः जलं तावत् शान्तं वर्तते काकाः अपि जलं पीत्वा गच्छन्ति इति स्तुतिः। कथयति अल्पाम्भस्त्वेन निन्दा वा इति। अम्भः नाम जलम्। किं भोः तावन्न्यूनं जलं यत् काकाः एव पातुं शक्नुवन्ति, ते एव तृप्ताः भवेयुः। अन्येषां कृते प्रयोजनमेव नास्ति, किं प्रयोजनम् अस्याः नद्याः इति उच्यते। अतः एवं रीत्या अधिकार्थवचनमत्र गम्यमानम् अस्ति। समीचीनम् इति अयं कश्चन विशेषः एतत् सूत्रगतः भवति। सम्यक्। अग्रे इदानीं पश्यामः। अन्नेन व्यञ्जनम् इति अस्ति सूत्रम्। तत्र अन्नेन इति तृतीयान्तं पदं वर्तते, तृतीया विभक्तेः एकवचनान्तं वर्तते। व्यञ्जनम् इति प्रथमान्तं वर्तते, प्रथमा विभक्तेः एकवचनान्तं वर्तते। एवं खलु।
प्रकृते तदेव सुपु सः सुपा समासः तत्पुरुषः तृतीया विभाषा इत्यादीनि पदानि अनुवृत्त्या लभ्यन्ते। सम्यक्। कथयति व्यञ्जनशब्दं व्याचष्टे, शब्दव्याचष्टे इति जातमस्ति मम व्याख्यायां। तत्र शब्दम् इति कर्तव्यं वस्तुतः, अनुस्वारः स्थापनीयः। व्यञ्जनशब्दं व्याचष्टे इति। संस्कारे इति मूले द्रष्टव्यं। संस्कारद्रव्यवाचकं व्यञ्जनं किं? संस्कारद्रव्यवाचकं। कथयति संस्क्रियते गुणविशेषवत्तया क्रियते। अनेन इति संस्कारः उपसेकादिसाधनं दध्यादि। उपसेकः नाम जलादिसेचनेन मृदुकरणम् उपसेकः इत्युच्यते। उपसेकादिसाधनं दध्यादि तद्वाचकमित्यर्थः इति। उपसेकादिसाधनं किं? दध्यादि। अतः सूत्रार्थः द्रष्टव्यः। संस्कारद्रव्यवाचकं तृतीयान्तम् अन्येन प्राग्वत् इति खलु। नाम अन्नस्य स्वादुत्वं वर्धेत, तदर्थं यद् उपयोगी भवति व्यञ्जनादिकं तद्वाचकं तृतीयान्तेन सुबन्तेन नाम तद्वाचकं यत् तृतीयान्तं तस्य अन्नवाचकेन शब्देन अन्नवाचकेन सुबन्तेन सह समासः भवति, तत्पुरुषश्च सह समासः भवति इति भावः। कस्य? संस्कारद्रव्यवाचकं तृतीयान्तम् अन्येन प्राग्वत् इत्येतस्य। सम्यक्। ततः अन्येनेति इत्यस्ति खलु, उदाह्रियते। नैव सूत्रार्थे एव कथयन्नस्ति व्याख्या। अन्येनेति अन्नम् ओदनः तद्वाचकशब्देन इत्यर्थः। भिस्सा स्त्री भक्तम् अन्धोन्नम् इति कोशः। अन्नं नाम ओदनस्य कृते अपि प्रयुज्यते शब्दः। अस्तु, अधुना उदाहरणं प्रस्तूयते। उदाहरणं च वर्तते एवं। दध्ना ओदनः दध्योदनः इति। एवं खलु। दध्ना ओदनः दध्योदनः। कथयति? आं, तर्हि पश्यन्तु। व्यञ्जनवाचकशब्दः दधि तृतीयान्तं, तच्च अन्नवाचकेन ओदन इत्यनेन सह समस्यते इति भावः। समीचीनम्। तत्र नाम दध्ना उपसिक्तम् अन्नम् इति भावः। अग्रे नन्विह दध्ना इति करणत्वस्य उपसिक्तपदापेक्षत्वात् असामर्थ्यात् कथमिह समासः? एवं खलु। नाम दध्ना उपसिक्तस्य इति खलु कथने। दध्ना उपसिक्तम् अन्नं दध्योदनम् इति उपसिक्तम् इति कथनीयं खलु। दध्ना ओदनं किं? दध्ना ओदनं जायते वा इति असामर्थ्यम् अस्ति। समासाय असामर्थ्यम् अस्ति। नाम अथ अर्थगता सम्पुष्टिः इव न जायमाना अस्ति। अतः असामर्थ्यात् समासः कथं स्यात्? कुतः? यतोहि समर्थः पदविधिः पदसम्बन्धी विधिः समर्थाश्रितो बोध्यः इति पूर्वमेव उक्तं खलु। एवं किल। इत्यत आह अन्तर्भूतेति मूले द्रष्टव्यम्। इह अन्तर्भूत उपसेकक्रियाद्वारा सामर्थ्यं। कथयति? उपसेकक्रियां विना दध्नः अन्नसंस्कारकत्व अनुपपत्या दध्ना इत्यस्य दधिकरणोपसेके वृत्तेः न असामर्थ्यमिति भावः। तदुक्तं भाष्ये युक्तार्थसम्प्रत्ययाच्च सामर्थ्यमिति। अन्तर्भूत उपसेकक्रियाद्वारा इत्युच्यते। एवं खलु। नाम प्रकृते
नाम साक्षात् अत्र उपसेकक्रियायाः चर्चा नास्ति, परन्तु अन्तर्भूता नाम अन्तः विद्यमाना वर्तते, नाम प्रसङ्गवशात् वा अथवा तत्र प्रसङ्गाक्षेपद्वारा अथवा प्रसङ्गाक्षिप्त उपसेकक्रियायाः अत्र नाम क्रियां पुरस्कृत्य अत्र सामर्थ्यम् उपपद्यते। अतः समासः अपि भवति, समासाय क्लेशोऽपि यः कोऽपि नास्ति। अतः अन्तर्भूत उपसेकक्रियां पुरस्कृत्य प्रकृते सामर्थ्यम् अस्त्येव इत्युच्यते, सामर्थ्याभावः नास्ति इति प्रतिपाद्यते इति कश्चन विशेषः अत्र उक्तः। समीचीनं। ततः अग्रिमं सूत्रं पश्यामः। अस्मिन् सूत्रे एतावानेव विशेषः। तत्रापि सामर्थ्यविषये एतादृशी एव चर्चा अग्रे अपि भविष्यति। अतः यथा अधुनैव चर्चितं तद्वद् अग्रेपि चर्चा अस्माभिः कर्तव्या। अग्रे सूत्रं वर्तते भक्षेण मिश्रीकरणम् इति। तत्र भक्ष्येण इति तृतीया विभक्तेः एकवचनान्तं वर्तते। मिश्रीकरणम् इति प्रथमा विभक्तेः एकवचनान्तं पदं भवति। मिश्रीकरणमित्येतस्य विग्रहं कथयन्नस्ति व्याख्याता। अस्तु, तदपि पश्यामः। परन्तु किं किम् अत्र अनुवर्तते इति चेत् सुप् सः सुपा सः सुपा समासः तत्पुरुषः तृतीया अपि च विभाषा इत्येते अत्र अनुवर्तन्ते। कथयति मिश्रीक्रियते खाद्यं। मूले सूत्रार्थः न प्रदत्तः, अतः साक्षात् नाम मूले उदाहरणमेव दत्तम्, अतः व्याख्याता अत्र व्याख्यानं कुर्वन् अस्ति, नाम सूत्रार्थं कथयन् अस्ति। कथयति मिश्रीक्रियते खाद्यं, खाद्यं नाम द्रव्यम् अनेन इति मिश्रीकरणं। तद् किं? गुडादिः, गुडादिः मिश्रीकरणं। तद्वाचकं नाम तद् मिश्रीकरणवाचकं यत्तृतीयान्तं भक्ष्यवाचकेन नाम भक्ष्यं यद् वर्तते तेन समस्यते इत्यर्थः इति सूत्रस्य अर्थो भवति। तर्हि कठिनद्रव्यं खाद्यं पृथुकादिभक्ष्यं विवक्षितं, नाम भक्ष्यद्वारा अत्र पृथुकादि भक्ष्यं यद्भवति, कठिनं यद्भवति तद् अत्र विवक्षितं वर्तते इति भावः। समीचीनं। ततः इति तु सूत्रस्य अर्थः। अधुना उदाहरणं प्रस्तूयते। उदाहरणं वर्तते गुडेन धानाः गुडधानाः इति। गुडेन धानाः कथयति धाना भृष्टयवे स्त्रियः इत्यमरः। भृष्टयवार्थे धाना शब्दः स्त्रीलिङ्गे प्रयुज्यते इति भावः। गुणेन मिश्राः धानाः इत्यर्थः। एवं खलु? कस्य? गुडधानाः इत्येतस्य गुडेन मिश्राः धानाः। तर्हि अत्रापि तद्वदेव, पूर्ववदेव। नाम तत्र किमुक्तं? दध्ना उपसिक्तः ओदनः दध्योदनः। तर्हि प्रकृते अपि गुडेन मिश्राः धानाः इत्युच्यमानं वर्तते। तर्हि मिश्रा इत्येतस्य समासे अथवा समस्तपदे अन्तर्भावः कुतः न भवति? यद् मिश्रा इति शब्दः एव, मिश्र इति शब्दः एव धाना इति शब्दस्य विशेषणत्वेन न स्वीक्रिये। यदि स्वीक्रियमाणं वर्तते तर्हि अस्य समावेशः समस्तपदे अपि कुतः न? यदि न, तर्हि असामर्थ्यात् प्रकृतसमासः कुतः? समासः न खलु स्यात्। अतः अत्र उच्यते किं? तदेव एतादृशम् एव पूर्वपक्षम् अथवा पूर्वपीठिकां निबध्नन् कथयन् अस्ति अग्रे व्याख्याता। किं कथयति? तद्द्रष्टव्यं। कथयति ननु
गुडकरणत्वस्य मिश्रपदापेक्षत्वात् न सामर्थ्यम् इत्यत्र आह नाम प्रकृते सामर्थ्यं न भवति भोः समासः कथं भवेत् अतः कथयति मिश्रणे इति मूले पश्यामः मिश्रणक्रियाद्वारा सामर्थ्यं नाम मिश्रणक्रियाद्वारा इह सामर्थ्यं भवति इति भावः कथयति गुडेन इत्यस्य गुडकरणमिश्रणे वृत्तिर्नासामर्थ्यादिति भावः गुडकरणे मिश्रे वृत्तेः न सामर्थ्यादिति भावः नाम प्रकृते मूले उक्तं खलु मिश्रणक्रियाद्वारा सामर्थ्यं नाम प्रकृतेपि तथैव नाम अन्तर्भूतमिश्रक्रियाद्वारा अत्रापि अन्तर्भूता एषा मिश्रक्रिया वर्तते या च प्रसङ्गादिना आक्षिप्यते आक्षेपाल्लभ्यते अतः तादृशम् आक्षेपं विधायैव प्रकृते सामर्थ्यमपि अस्ति अतः समासायापि क्लेशः नास्ति इति प्रतिपाद्यते सम्यक् इति एतावान् विशेषः एतत् सूत्रगतः भवति अधुना वयम् अग्रिमं सूत्रं प्रविशामः पश्यामः व्याख्याता किं कथयति मूले च किम् अस्ति इति चतुर्थी इति व्याख्याता कथयति मूले सूत्रमस्ति चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः इति तत्र पदपरिचयः आदौ प्राप्तव्यः चतुर्थी इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति तदर्थार्थबलिहितसुखरक्षितैः इति तृतीयाविभक्तेः बहुवचनान्तं भवति द्वे पदे सूत्रे वर्तेते व्याख्याता कथयति प्रत्ययग्रहणपरिभाषया चतुर्थीत्यनेन चतुर्थ्यन्तं गृह्यते नाम चतुर्थी इति त्रयाणां प्रत्ययानां ङेभ्यां भ्यस् इत्येतेषां संज्ञा विशेषः चतुर्थी नाम प्रत्यय एव अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति अत्र अवगन्तव्यम् अतः चतुर्थ्यन्तम् इति अर्थः अत्र अवगन्तव्यः अग्रे कथयति व्याख्याता तदर्थ अर्थबलिहितसुखरक्षित एतेषां द्वन्द्वः पुनः तदर्थ इत्यत्रापि विग्रहः द्रष्टव्यः खलु तस्मै इदं तदर्थं तदर्थञ्च अर्थश्च बलिश्च हितञ्च सुखञ्च रक्षितञ्च तत्र तदर्थार्थबलिहितसुखरक्षितानि तैः तदर्थार्थबलिहितसुखरक्षितैः इति इतरेतरयोगद्वन्द्वसमासः अत्र अवगन्तव्यः व्याख्याता कथयति चतुर्थ्यन्तम् एतैः षड्भिः समस्यते इति तत्पुरुषः इति फलितम् एवं खलु कथयति तदर्थ इत्यत्र तच्छब्देन चतुर्थ्यन्तार्थो विवक्षितः चतुर्थ्यन्तं यद् वर्तते तदर्थः चतुर्थ्यन्तार्थः विवक्षितः केन तदर्थशब्देन तद् उदाहरणे इतोपि स्पष्टीभविष्यति अग्रे कथयति तस्मै चतुर्थ्यन्तार्थाय इदं तदर्थं तस्मै इदं तदर्थं परन्तु तस्मै कस्मै चतुर्थ्यन्तार्थाय इदं नाम चतुर्थ्यन्तं यद् वर्तते तन्निमित्तम् इदं तदर्थम् अथवा चतुर्थ्यन्तार्थाय इदं तदर्थं तद् उदाहरणे इतोपि स्पष्टीभविष्यति इत्युक्तमेव कथयति अर्थेन नित्यसमासः इति वक्ष्यमाणः समासः अर्थेन नित्यसमासः विशेष्यलिङ्गता च वक्तव्यम् इति अचिरेण अग्रे पठिष्यते तेन समासः भवति तेन वार्तिकेन इत्यर्थः सम्यक् अग्रे कथयति
चतुर्थ्यन्तवाच्यप्रयोजनकं यत् तत् तदर्थमिति पर्यवस्यति। तदाह चतुर्थ्यन्तार्थाय इत्यादिना सूत्रार्थः द्रष्टव्यः मूले। चतुर्थ्यन्तार्थाय यत् तद्वाचिना अर्थादिभिः च चतुर्थ्यन्तं वा समस्यते। चतुर्थ्यन्तम् अनुस्वारः स्थापनीयः। चतुर्थ्यन्तं वा समस्यते इति चतुर्थ्यन्तं वा प्राग्वत् नाम अत्र तत्पुरुषसमासः भवति इति भावः। अग्रे कथयति तदर्थेनेति मूले उक्तं खलु तदर्थेन प्रकृतिविकृतिभाव एव कथयति तदर्थेन समासः इति यदुक्तं तत् प्रकृतिविकृतिभाव एव भवति न तु अन्यत्र इति भावः। नाम प्रकृतिविकृतिभावे एव समासः अयं भवति। कुत इत्यदाह बलिरक्षितेति मूले उक्तं बलिरक्षितग्रहणात् ज्ञापकात्। यदि तादर्थ्यमात्रे अयं समासः स्यात् प्रकृतिविकृतिभावः एव नोच्येत तर्हि बलिरक्षितग्रहणं व्यर्थं स्यात्। एवं खलु भूतेभ्यः बलिः गोभ्यः रक्षितं तृणम् इत्यत्रापि बलेर्भूतार्थतया रक्षिततृणस्य गवार्थतया च तदर्थ इत्येव समाससिद्धेः इति भावः। अतः प्रकृतिविकृतिभावे एव अयं समासः भवति। नाम तदर्थेन चतुर्थ्यन्तस्य समासः प्रकृतिविकृतिभावे गम्यमाने एव नान्यथा। तच्च प्रकृतिविकृतिभावस्य स्फुटता इतोपि उदाहरणे भविष्यति। अतः उदाहरणं पश्यामः। प्रथमं यूपायदारु यूपदारु इति साधनीयं खलु। तत्र कथयति अत्र नाम यूपायेति व्याख्याता कथयति अत्र चतुर्थ्यन्तवाच्ययूपार्थं दारु। चतुर्थ्यन्तवाच्यं किं कः यूपः एवं खलु स्तम्भविशेषः। तदर्थम् इदं दारु यूपाय दारु। तर्हि यूपः विकृतिः अस्ति दारु प्रकृतिः अस्ति। अतः प्रकृतिविकृतिभावः अत्र अस्ति। दारु यदा विकृतिं प्राप्स्यति तदैव यूपरूपं गृहीष्यति। अतः एतादृशः प्रकृतिविकृतिभावः अत्र अस्ति। कथयति अतः अतो दारुशब्देन यूपाय इत्यस्य समासः। सम्यक् यूपाय दारु यूप ज्ञे दारुसु अन्यां प्रक्रियां वयं जानीमः। तदेव कथयति यूपस्य दारु विकृतित्वाच्च नाम यूपः यः वर्तते तस्य दारु विकृतित्वं वर्तते। प्रकृतिः दारुः चेत् यूपः विकृतिभूतः इति भावः। कथयति तक्षादिना अष्टाशीकृत वृक्षस्य एव यूपशब्दार्थत्वात्। अष्टाशीकृतवृक्षस्य एव यूपशब्दार्थत्वात् नाम अष्टाशीकृतवृक्षः नाम कश्चन वृक्षविशेषः भवति तक्षादिना नाम तत्र तस्य अनपेक्षितमंशं निष्कास्य तत्र रूपविशेषं प्रदाय आकृतिविशेषं प्रदाय यूपस्य निर्माणं क्रियते। एवं खलु। अतः प्रकृतिविकृतिभावः अत्र वर्तते। एवं खलु अत एव च समासः अग्रे कथयति अथ प्रकृतिविकृतिभावग्रहणस्य प्रयोजनमाह नेहेति न अत्र न क्व न रन्धनायेति इति कथयति। तत्र प्रत्युदाहरणमिदं भवति किं रन्धनाय स्थाली कोऽर्थः पाकाय इत्यर्थः नाम पाकाय स्थाली। रन्धनं नाम पाकः। कुतः कथयति रथहिंसायाम् इह पाको विवक्षितः।
एवं खलु भावे ल्युट् रधधातोः भावे ल्युट् अत्र भवति। अनादेशः कथयति रधिजभोरचि इति नुम् कथयति स्थाल्याः चतुर्थ्यन्तवाच्यपाकार्थत्वे अपि प्रकृतिविकृतिभावविरहात् न समासः। यथा यूपायदारुः, दारुः प्रकृतिः, यूपः विकृतिः। तद्वत् प्रकृतेः स्थाली प्रकृतिः चेत् रन्धनं विकृतिः न। पाकः स्थाल्याः भवति वा? न खलु। पाकस्तु स्थाल्यां भवति। पाकः कस्य भवति? तण्डुलादेः भवति। अतः प्रकृतिविकृतिभावः अत्र नास्ति इति कृत्वा समासः नास्ति। समासः कर्तुं नैव शक्यते। यदि प्रकृतिविकृतिभावप्रतिबन्धः न स्यात् अथवा अयं सिद्धान्तः अत्र अपेक्षितः न स्यात् तर्हि रन्धनस्थाने इति अनिष्टः प्रयोगः अपि तत्र स्यात्। सम्यक्। अग्रे कथयति ननु अश्वेभ्यः घासः, घासः नाम यद्भुज्यते तैः, तृणविशेषः, अश्वघासः, धर्माय नियमः, धर्मनियमः इत्यादौ कथं तदर्थेन समासः? कुतः? कथयति प्रकृतिविकृतिभावविरहादित्यत आह। नाम प्रकृतिविकृतिभाव एव नास्ति खलु, अतः आह। किमाह? अश्वघासादयस्तु षष्ठीसमासाः इति। एवं खलु। नाम तत्र अश्वाय घासः धर्माय नियमः इति न, अश्वस्य घासः धर्मस्य नियमः। नाम सम्बन्धषष्ठिं पुरस्कृत्य तत्र समासः अवगन्तव्यः इति। तत्र एवं रीत्या अश्वघासादिशब्दाः समाधेयाः इति भावः। कथयति न चैवं रन्धनाय स्थारीत्यत्रापि षष्ठीसमासः स्यादेव इति प्रकृतिविकृतिभावनियमः व्यर्थिति वाच्यं। कथयति शाब्दबोधे सम्बन्धत्वतादर्थ्यविकृतवैलक्षण्येन उक्तनियमसाफल्यात्। नाम शाब्दबोधे सम्बन्धतादर्थ्यत्ववैलक्षण्येन, नाम सम्बन्धत्वं भिन्नं भवति, तादर्थ्यत्वं भिन्नं भवति। सम्बन्धत्वे सति तु रन्धनस्य स्थारी रन्धनस्थारी इति भवत्येव, परन्तु तादर्थ्यत्वं तत्र यदि स्यात् तर्हि प्रकृतिविकृतिभावे सत्येव समासः, तादर्थ्यविवक्षायां तु समासः न इति तादर्थ्यवैलक्षण्यपक्षे उक्तनियमस्य प्रयोजनमस्ति एव। सम्बन्धषष्ठ्यन्ततया समासः भवतु नाम तदेव कथयति। एवञ्च रन्धनस्य स्थारी इति सम्बन्धत्वेन भाने षष्ठीसमासः इष्टः एव, तादर्थ्यत्वेन भाने चतुर्थीसमासवारणाय तु प्रकृतिविकृतिभावनियमाश्रयणमित्यास्तां तावत्। तदेवं तदर्थ इत्यंशः प्रपञ्चितः। एवं खलु। अग्रे कथयति अथ इदानीम् अर्थशब्देन चतुर्थ्यन्तस्य समासे विशेषमाह। वार्तिकमस्ति। अर्थेनेति मूले द्रष्टव्यम्। अर्थेन नित्यसमासो विशेष्यलिङ्गता चेति वक्तव्यम् इत्यस्ति। अर्थेन इति तृतीयान्तं भवति, नित्यसमासः इति प्रथमान्तं भवति। विशेष्यलिङ्गता, विशेष्यस्य लिङ्गता, विशेष्यलिङ्गता प्रथमान्तं पदं भवति। च अव्ययम् इति अव्ययं वक्तव्यम् इत्यपि अव्ययम्। कथयति अर्थशब्देन चतुर्थ्यन्तस्य नित्यसमासः इति वक्तव्यम्। अग्रे कथयति अन्यथा विभाषाधिकाराद् विकल्पः स्यात्। विकल्पस्तु अत्र न भवति इति भावः। विशेष्यस्य प्रधानस्य यल्लिङ्गं तल्लिङ्गम् इत्यपि वक्तव्यं। नाम वार्तिकस्य अर्थः अयमुच्यमानः वर्तते। अन्यथा अर्थशब्दस्य नित्यं पुल्लिङ्गत्वात् परवल्लिङ्गं तन्तु तत्पुरुषयोः इति पठिष्यते अग्रे। इति सर्वत्र पुल्लिङ्गतैव स्यादिति पुल्लिङ्गतैव स्यादिति तदर्थः। सम्यक्। अर्थशब्दोऽत्र वस्तुपरः। कुतः? अर्थो विधेय रै वस्तुप्रयोजननिवृत्तिषु, नाम एतेषु अर्थेषु अर्थशब्दः प्रयुज्यते इति भावः इत्यमरः। अमरकोशः अपि
प्रमाणत्वेन प्रस्तुतः। एवं खलु कथयति इह उपकारकं वस्तु विवक्षितम् इति अभिप्रेत्य उदाहरति। द्विजाय अयं द्विजार्थः सूपः इति। तत्र द्विजाय अयम् इति अश्वपदविग्रहः, यतोहि नित्यसमासः खलु, नित्यसमासस्य तु अश्वपदविग्रहः एव भवति। तत्र अर्थशब्दस्थाने अयमिति शब्दः नाम विग्रहे नित्यसमासत्वेन अश्वपदविग्रहौचित्यात्। एवं खलु द्विजाय इति तादर्थ्यचतुर्थी वाच्या इति पूर्वं पठितं खलु। तदन्तस्य अर्थशब्देन समासः विशेष्य सूपशब्दस्य पुल्लिङ्गत्वात् समासस्य पुल्लिङ्गता च द्विजस्य उपकारकः सूपः इत्यर्थः। द्विजाय अयं द्विजार्थः सूपः। उदाहरणं किं? द्विजार्थः इति। द्विजायमिति लौकिकविग्रहः भवति, द्विजगे अर्थः इति अलौकिकविग्रहः भवति। चतुर्थी तदर्थार्थबलिहितसूत्रक्षितैः इत्यनेन समासः भवति। एतेन वार्तिकेन अर्थेन नित्यसमासः विशेष्यलिङ्गता च इति वक्तव्यमिति विधानं क्रियते। नाम नित्यसमासमुच्यते, विशेष्यलिङ्गता च उच्यते। ततः तदेव प्रातिपदिकसंज्ञा सुबुलुक् इत्यादिकं भवति। द्विजार्थः सूपः, द्विजार्थः इति उदाहरणं तत्र साध्यते इति भावः। समीचीनं। ततः द्विजार्थाय वा गूरिति इत्यस्ति। व्याख्याता कथयति द्विजाय इयम् इति विग्रहः। सम्यक्। अर्थशब्दस्य नित्यपुल्लिङ्गत्वेपि परपुल्लिङ्गं दद्वा तत्पुरुषयोः इति पुल्लिङ्गं बाधित्वा अनेन वार्तिकेन विशेष्यलिङ्गानुसारं स्त्रीलिङ्गता। विशेष्यं किं? यवागूः, तच्च स्त्रीलिङ्गे भवति। सम्यक्। अग्रे द्विजार्थं पयः इति नपुंसकलिङ्गे अस्ति विशेष्यं किं? पयः। कथयति द्विजाय इदं पयः इति विग्रहः। अत्र विशेष्य लिङ्गानुसारात् नपुंसकत्वं। कथयति भाष्ये तु चतुर्थ्या एव तादर्थ्यस्य उक्तत्वात् उक्तार्थानामप्रयोगः इति न्यायेन अर्थशब्देन विग्रह अप्रसक्तेर्नित्यसमासत्वं न्यायसिद्धमेव। गुरोः इदं गुर्वर्थम् इत्यादौ इव लिङ्गमपि लोकतः एव सिद्धमिति वार्तिकमिदं प्रत्याख्यातं। नाम भाष्ये अस्य वार्तिकस्य प्रत्याख्यानं कृतं वर्तते। समीचीनम्। इदानीं तदर्थ अर्थ इति विषयद्वयेन समासः सम्पन्नः। कस्य? चतुर्थ्यन्तस्य। तत्सम्बद्धानि उदाहरणानि सम्पन्नानि इति भावः। अधुना अग्रे तत्र बलिहित सुख रक्षित इत्येते वर्तन्ते खलु शब्दाः। तत्सम्बद्धानि उदाहरणानि अग्रे दीयमानानि वर्तन्ते। भूतबलिः मूले अस्ति खलु। भूतबलिः कथयति भूतेभ्यः बलिरिति विग्रहः। कथयति तादर्थ्यचतुर्थ्यन्तस्य बलिशब्देन समासः। एवं खलु तादर्थ्यचतुर्थ्यन्तस्य बलिशब्देन अत्र समासः भवति। तावदेव भूतबलिः। अत्र प्रकृतिविकृतिभावः नास्ति, तदर्थविषये एव। गोहितमिति गोभ्यः हितमिति विग्रहः गवानुकूलमित्यर्थः। हितयोगे च इति शेषषष्ठ्यापवादश्चतुर्थी विभक्त्यर्थप्रकरणे इदं वार्तिकं पठितमस्ति। तदन्तस्य हितशब्देन समासः। गोरक्षितमिति तृणादिकमिति शेषः। इदं तृणादिकं गोरक्षितं वर्तते इति शेषः। गोभ्यः रक्षितमिति विग्रहः। तादर्थ्यचतुर्थ्यन्तस्य रक्षितशब्देन समासः इति उच्यते। समीचीनम्। इति एतेषु उदाहरणेषु कश्चन विशेषः, अस्मिंश्च सूत्रे कश्चन विशेषः अयं भवति। सम्यक्। एवञ्च तत्र चतुर्थी समासप्रपञ्चनम् अपि अत्र सम्पन्नं भवति। चतुर्थी तत्पुरुषसमासः।
अधुना पञ्चमी तत्पुरुषसमासविषये वयं पठामः। सूत्रम् अस्ति अग्रे पञ्चमी भयेन इति। तत्र पञ्चमी इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं पदं भवति। भयेन इति तृतीयान्तं भवति, तृतीयाविभक्तेः एकवचनान्तं पदं भवति। पूर्वदेव समासः तत्पुरुषः सुप् सः सुपा विभाषा इत्यादिकं सर्वमत्र अनुवर्तते। पञ्चमी अस्ति चेत् प्रत्ययग्रहणे तदन्ताः ग्राह्याः। यतोहि पञ्चमी ङसिभ्यां भ्यस् इति प्रत्ययत्रयस्य नाम वर्तते। व्याख्याता कथयति मूले अर्थः न दत्तः स्पष्टत्वात् व्याख्यात्रा अर्थः उच्यमानः वर्तते। पञ्चम्यन्तं भयशब्देन सुबन्तेन समस्यते इत्यर्थः इत्युक्तम्। उदाह्रियते चोरात् भयं चोरभयं कथयति भीत्रार्थानां भयहेतुः इति अपादानत्वात् पञ्चमी। तदिदं च कारकप्रकरणे पठितं सम्यक्। चोरात् भयं चोरभयं, रावणात् भयं रावणभयम्, एवं किमपि अन्यानि अपि उदाहरणानि शक्यन्ते। अत्र पुस्तकस्थानि एव उदाहरणानि भवन्ति इति तु नास्ति। सम्यक्। ततः अग्रे वार्तिकमत्र वर्तते। भयभीतभीतिभीभिरिति मूले पश्यामः। भयभीतभीतिभीभिरिति वाच्यम् इति अस्ति वार्तिकम्। भयं च भीतश्च भीतिश्च भीश्च भयभीतभीतिभियः ताभिः भयभीतभीतिभीभिः तृतीयाविभक्तेः बहुवचनान्तमिदम् इति अव्ययं वाच्यमिति प्रथमान्तम्। किं कथयति व्याख्याता? सूत्रे भयशब्दस्य एव ग्रहणात् भीतादेः अप्राप्ते समासे वचनं नाम एतदर्थमिदं वचनमारब्धं वर्तते। नाम पञ्चम्यन्तं तत्र भीतिभीतिभिः एवं खलु सुबन्तैः समस्यते इति वक्तव्यं। यतोहि एतैः सह अपि समासः दृश्यते इति। वृकभीत इति वृकात् भीतः वृकभीतः कथयति व्याख्याता कथयति वृकभीतिः वृकभीः इत्यपि उदाहर्यम् अत्र भाष्ये न इति तु उदाहरणानि चर्चितानि। अग्रे कथयति तत्र अत्र भाष्ये अपर आह इत्युक्त्वा भयनिर्गतजुगुप्सुभिरिति वक्तव्यम् इत्युक्त्वा वृकभयं ग्रामनिर्गतः अधर्मजुगुप्सुः इत्युदाहृतं चोरत्रस्तः भोगोपरतः इत्यादौ सुप्सुपा इति वा मयूरव्यंसकादित्वाद् वा समासः। नाम भाष्ये कृतं विचारमपि कथयन् अस्ति व्याख्याता इति एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते व्याख्याता इङ्गितं करोति अपेतापोढः इति कथयति। मूले पश्यामश्चेत् तत्र अपेतापोढः मुक्तपतितापत्रस्तैरल्पशः इति भवति सूत्रमिदं। तत्र अपेतश्च अपेतापोढमुक्तपतितापत्रस्तैः इति प्रथमं पदं भवति। तृतीयाविभक्तेः बहुवचनान्तं भवति। अपेतश्च अपोढश्च मुक्तश्च पतितश्च अपत्रस्तश्च अपेतापोढमुक्तपतितापत्रस्ताः तैः अपेतापोढमुक्तपतितापत्रस्तैः तृतीयाविभक्ते बहुवचनान्तम् इत्युक्तमेव अल्पशः इति अव्ययं भवति शस्प्रत्ययान्तम्।
बफल्पार्थात् चस्कारकादन्यतरस्यामिति तद्धितेषु पठिष्यते एषा व्यवस्था। अल्पशः इति कथम् अव्ययं भवति इति। समीचीनम्। ओह्, कथयन्नस्ति खलु व्याख्याता अपि, पश्यामः। आम्, अत्र किं किम् अनुवर्तते तदेव सः सुपा समासाः तत्पुरुषः विभाषा पञ्चमी भयने इत्यतः पञ्चमी तत्पुरुषसमासस्य द्वितीयं सूत्रमिदं। व्याख्याता कथयति अल्पशः इति स्वार्थे शस् अरेव निपातनात्। ओह्, न तेन न भवति, तत्र तु भिन्नः एव अर्थः। अत्र तु स्वार्थे शस् वर्तते, एतेन निपातनवशात्, नाम अत्र सूत्रे निपातनवशादेव स्वार्थे शस् प्रत्ययः अत्र अवगन्तव्यः इति भावः। तद्धितेषु पठिष्यते यः शस् सः तु प्रायः अर्थान्तरे वा इति पश्यामः भवतु। तदाह अल्पं पञ्चम्यन्तमिति इत्यस्ति। सूत्रार्थः द्रष्टव्यः। एतैः सह अल्पं पञ्चम्यन्तं समस्यते, सः तत्पुरुषः। सम्यक्। नाम कानिचन सुबन्तानि तादृशानि वर्तन्ते येषाम् अपेत अपोढमुक्त पतित अपत्रस्ता इत्येतत् प्रकृतिकैः सुबन्तैः सह समासः भवति। स च तत्पुरुषः समासः भवति इति अवगन्तव्यम्। अल्पं पञ्चम्यन्तं व्याख्या अल्पं पञ्चम्यति पञ्चम्यन्तमिति कथयति बफल्पार्थात् छस्कारकादन्यतरस्याम्। आं, तद्विषयेपि चर्चां कुर्वन् अस्ति। बफल्पार्थात् छस्कारकादन्यतरस्याम् इति तद्धितेषु यत् पठिष्यते इति शस्तु न भवति। बफल्पार्थान् मङ्गलवचनमिति वक्ष्यमाणत्वात् तत्र अर्थे कश्चन नियमविशेषः, कश्चन परिधिविशेषः उपनिबद्धः वर्तते वार्तिककृता। अतः तत्र मङ्गलवचने सत्येव अयं शस् प्रत्ययः भवति इति सर्वमपि अग्रे स्फुटीभविष्यति। सम्यक्। ततः अग्रे वस्तुतः व्याख्यात्रा तु सूत्रान्तरमेव आरभ्यते, परन्तु मूले द्रष्टव्यम्। उदाहरणानि सन्ति खलु, मूले सूत्रार्थः उक्तः खलु, एतैः सह अल्पं पञ्चम्यन्तं समस्यते, सः तत्पुरुषः सुखापेतः। अल्पशः किमिति प्रत्युदाहरणे अपि स्फुटीभविष्यति। सुखापेतः कथं विग्रहः? सुखात् अपेतः। अपेतः नाम दूरस्थः, दूरः वा इति। तर्हि तत्र तदेव सुख ङसि अपेतसु इति अलौकिकविग्रहः अपेतापोढमुक्त पतितपत्रास्तैरल्पशः इत्यनेन सूत्रेण समासः प्रातिपदिकसंज्ञा सुलुक् अपेतमुक्त नैव सुखापेतः इति रूपं तत्र सिद्धं भवति। एवं खलु। अग्रे किमस्ति? अपेत अपोढः, अपोढः शब्दः अस्ति खलु, कल्पनापोढः इत्यस्ति। तर्हि कथं विग्रहः? कल्पनायाः अपोढः इति, कल्पनायाः इति पञ्चम्यन्तं भवति। विग्रहादिकं समासविधानादिकं तत्सर्वं पूर्ववदेव। अपोढः नाम बाधितः, कल्पनायाः बाधितः। मुक्तशब्दस्य उदाहरणं ददाति चक्रमुक्तः। एवं खलु। चक्रमुक्तः, तत्र चक्राद् मुक्तः इति विग्रहः, समासः एतेन सूत्रेण। अग्रे कः शब्दः? पतित इति वर्तते। स्वर्गपतितः, स्वर्गात् पतितः इति विग्रहः। अग्रे कः शब्दः? अपत्रस्तः इति। किमुक्तं? तरङ्गापत्रस्तः। अपत्रस्तः नाम क्षिप्तः, अपाकृतः वा इति वा। तरङ्गात् अपत्रस्तः, तरङ्गापत्रस्तः इति विग्रहादिकं ज्ञेयं।
सम्यक् इति तु इमानि उदाहरणानि। प्रत्युदाहरणं दत्तम्। अल्पशः किम्? अल्पं पञ्चम्यन्तं समस्यते इति कुतः इति भावः। अल्पशः किं? प्रासादात् पतितः। एवं खलु? प्रकृते समासः नापि भवति। एवं खलु? नाम कानिचन एव पञ्चम्यन्तानि तानि वर्तन्ते, यैः सह अपेतादि नाम कानिचनैव पञ्चम्यन्तानि सन्ति येषाम् अपेतादिभिः सह समासः भवति, सर्वाणि न। अतः क्वचित् नापि भवति। अल्पशः नाम अल्पशः एव अयं समासः वर्तते, सर्वत्र सर्वथा तु न भवति इति भावः। प्रासादात् पतितः, अत्र प्रासादपतितः इति समासो न भवति इति भावः। सम्यक्। तच्च प्रयोगं दृष्ट्वापि निर्णेतुं शक्यते। एवं खलु? व्याख्याता तु अत्र बहु विशेषं न उक्तवान्, यतोहि मूले एव सर्वं स्पष्टम् अस्ति इति कृत्वा। समीचीनं भवतु। नाम इदानीं वयं अत्र अद्यतनपाठस्य उपसंहरणं कुर्मः, मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्पुरुषसमासप्रकरणस्यास्य अस्माकं क्रमे एषः तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।